श्री गुरुभ्यो नमः श्री परमगुरुभ्यो नमः श्री परात्परगुरुभ्यो नमः श्री परमेष्ठिगुरुभ्यो नमः श्री सोशाखा गुरुभ्यो नमः श्री कामशाखा गुरुभ्यो नमः सर्वेभ्यो गुरुभरेभ्यो नमो नमः वन्देऽहं मङ्गलात्मानं भासदु वन्दे विग्रहं याज्ञवैद्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभः जितेन्द्रियं जितक्रोधः सदा ध्यानपरायणम् आनन्दं निलयं वन्दे योगानन्दमुनिस्परं वेदान्तवेद्यं सकलादवैद्यं दया सुधासिन् वरनन्तरूपं श्रीयाज्ञवैद्यं परिपूर्णचन्द्रं श्रीमद्गुरोनित्यमहं नमामि गणनाथ सरस्वती रविशुक्रो बृहस्पति पञ्चैतानि स्मरं नित्यो वेदवारि प्रवर्तते वन्दे श्री शारदां देवी विष्माधि पञ्चदेवतः गुरुं च रामचन्द्रं च वासुदेवाभिधानकं वेदस्य शिवो वेदो वेदध्यायि सदा शिव तस्मादित्यप्रयुक्तेन वेद एव सदा पठेत् हरिः ओं गणानां त्वा गणपतिग्नो हवामहे प्रियाणां त्वा प्रियपतिग्नो हवामहे निधीनां त्वा निधीपतिग्नो हवामहे वसो